सर्वविद्यानामीश्वर सर्वभूतानां सहस्रशीर्ष पुरुषः भोमिं विश्वतो मृत्वाेदं सर्वतामृतत्वस्येशा नः एता वास्य महिमा पाद अस्य विश्वाभोतारी त्रिपादोर्दयेत्पुरुषः तद विश्वं न ग्रामतो तस्माद्विरा न जायत स जातो अत्यरिच्यता

पर जो के मुख्यम से मुखमा वोरो तो, वो तदश्य चंद्रमा मनसो जाता चक्ष शौर्य अजाता मुखाइंद्रजादी प्राणाद्वाय न जायता नाभ्यासेदन्तरे चेत् उत्सवर्तता पभ्याम्भो विद्य शस्त्रोत्रात्